त्वम् भक्तसुलभे सर्वकार्यविधायिने कलौ हि कार्यसिद्ध्यर्थम् उपायम् ब्रूहि यत्नदः देव्योवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेषु साधनम् मया त्वमेव स्नेहेन बिम्बास्तुतिः प्रकाश्यते ॐ अस्य श्रीदुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्टुप्छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीदुर्गा प्रीत्यर्थम् सप्तश्लोकी दुर्गा पाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मिता हरसि भीतिमशेषजन्तोः स्वस्ति स्मिता मतिमतीव शुभाम् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यापि हरे देवे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभयस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिताया श्वेताम् प्रयान्ति सर्वबाधा प्रशमनम् त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् ॐ श्री दुर्गाय